ॐ श्रीगणेशाय नमः। अथ श्री स्कन्दमाता स्तोत्रम्। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्चसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्चसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्चसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं। शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृढवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनी शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृढवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृढवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुतां अतर्क्यरोचिरुविदां। विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ-सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ-सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्धधारिणीं समग्रतत्त्वसागरं पार पार कहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाट रत्न भास्करां जगत्प्रदीप्ति भास्करां महेन्द्र कश्यपार्चितां सनत्कुमार संस्तुतां सुरासुरेन्द्र वन्दिता यथार्थ निर्मलाद्भुतां अतर्क्य रोचिरुविजां विकार दोष वर्जितां मुमुक्षुभिर्विचिन्तितां विशेष तत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पार पार कहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाट रत्न भास्करां जगत्प्रदीप्ति भास्करां महेन्द्र कश्यपार्चितां सनत्कुमार संस्तुतां सुरासुरेन्द्र वन्दिता यथार्थ निर्मलाद्भुतां अतर्क्य रोचिरुविजां विकार दोष वर्जितां मुमुक्षुभिर्विचिन्तितां विशेष तत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पार पार कहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाट रत्न भास्करां जगत्प्रदीप्ति भास्करां महेन्द्र कश्यपार्चितां सनत्कुमार संस्तुतां सुरासुरेन्द्र वन्दिता यथार्थ निर्मलाद्भुतां अतर्क्य रोचिरुविजां विकार दोष वर्जितां मुमुक्षुभिर्विचिन्तितां विशेष तत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां। वृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणी सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पसाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं। स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीम् अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां। जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणी समग्रतत्त्वसागरं पार पार गहरां शिवा प्रभा समुज्ज्वलां स्फुच्छ सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छसागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारुभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवी पाहि मां। नमामि स्कन्दमाता स्कन्दधारिणीं समग्रतत्त्वसागरं पारपारगहरां शिवाप्रभासमुज्ज्वलां स्फुच्छ-सागशेखरां ललाटरत्नभास्करां जगत्प्रदीप्तिभास्करां महेन्द्रकश्यपार्चितां सनत्कुमारसंस्तुतां सुरासुरेन्द्रवन्दिता यथार्थनिर्मलाद्भुताम् अतर्क्यरोचिरुविदां विकारदोषवर्जितां मुमुक्षुभिर्विचिन्तितां विशेषतत्त्वमुचितां नानालङ्कारभूषितां मृगेन्द्रवाहनाग्रजां सुशुद्धतत्त्वतोषणां त्रिवेदमारभूषणां सुधार्मिकौपकारिणीं सुरेन्द्रवैरिघातिनीं शुभां पुष्पमालिनीं स्वर्णकल्पशाखिनीं तमोन्धकारयामिनीं शिवस्वभावकामिनीं सहस्रसूर्यराजिकां धनञ्जयोग्रकारिकां सुशुद्धकालकन्दला सुभृडवृन्दमज्जुलां प्रजायिनी प्रजावती नमामि मातरं सतीं स्वकर्मकारणे गतिं हरिप्रिया च पार्वतीं अनन्तशक्तिकान्तिदां यशो अर्थभुक्तिमुक्तिदां पुनः पुनर्जगद्धितां नमाम्यहं सुरार्चितां जयेश्वरी त्रिलोचने प्रसीद देवि पाहि माम्।